नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे भवतां स्वागतम् अस्ति। अद्य 34+200तमः पाठः प्रारभ्यते। विगते पाठे शूं प्राणिगर्भ विमोचने इति धातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। तत्र शूं धातोः तिङन्तपदप्रयोगस्य ग्रन्थेषु उदाहरणम् उपस्थाप्यते। यथा एकं सुभाषितम् अस्ति, कल्पद्रुमः कल्पितमेव सूते, सा कामधुक् कामितमेव दोग्धि, चिन्तामणिश्चिन्तितमेव दत्ते, सतां हि संगः सकलं प्रसूते। अत्र सूते प्रसूते प्र इति उपसर्गपूर्वकस्य प्रयोगः श्लोकेऽस्मिन् वारद्वयम् आगतः। लिटि लकारे सुधातोः प्रथमपुरुषैकवचने रूपं भवति सुषुवे। तस्य प्रयोगस्यापि एकम् उदाहरणं प्रस्तूयते। तदस्ति महाकवि कालिदास प्रणीते रघुवंश महाकाव्ये। ब्राह्मे मुहूर्ते किल तस्य देवी कुमारकल्पं सुषुवे कुमारम्, अतः पिता ब्रह्मण एव नाम्ना तमात्मजन्मानमजं चकार। रघुः महाराजः आत्मजन्मानं पुत्रम् अजम् अज इति नाम्ना अज इति नामकं ख्यापयामास, नामकरणं कृतवान्। यतो हि सः ब्राह्मे मुहूर्ते सञ्जातः, अतः ब्रह्मणः एव नाम्ना तस्य नामकरणं कृतं। शूं धातोः केचन प्रयोगाः उद्धृताः। तथैव आस उपवेशने इति आस धातुः पठितः। तस्य तिङन्तप्रयोगस्य उदाहरणम् आस्ते भग आसीनस्योर्ध्वस्तिष्ठति तिष्ठतः, शेते निपद्यमानस्य चरति चरतो भगः। तत्र आस्ते इति प्रयोगः। आसीनस्य भगः आस्ते। यः सदैव उपविष्टो भवति, अलसः जनः यः कर्मणि न प्रवर्तते, तस्य भगः अपि उपविष्ट एव भवति। कस्य भगः चरति? यः स्वयं चरति, निरन्तरं कर्मणि प्रवर्तमानो भवति, तस्य भगः अपि वेगेन धावति। अतः चरैवेति चरैवेति। तत्र आस्ते इति लटि लकारे प्रथमपुरुषैकवचने प्रयोगः। आसीनस्य आसीन शब्दोपि आस् धातोः एव लटि लकारे लटः स्थाने शानजादेशे ईदासः इति सूत्रेण शानचः आकारस्य ईकारादेशे आसीन इति प्रातिपदिकं सिद्ध्यति। तस्य प्रयोगः आसीनस्य षष्ठे एकवचने।
आसीनः इति पदं प्रयुज्यते, पदासीनः, मंचासीनः, व्यासपीठासीनः, आसीन शब्दस्य प्रयोगः प्राचुर्येण भवति। अग्रे यः धातुः आगच्छति, यस्य प्रयोगाः इदानीं निगद्यन्ते, शीं स्वप्ने, तस्यापि धातोः प्रयोगः तस्मिन् श्लोके अस्ति। शेते निपद्यमानस्य, शेते इति प्रयोगः लटि लकारे प्रथमपुरुषैकवचने भवतु। अद्य शीं स्वप्ने इति धातुम् आरभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। शीं धातुः ङित् वर्तते, ङित्वात् आत्मनेपदी अस्ति। शीं धातोः लटि लकारे आत्मनेपदे प्रथमपुरुषैकवचने तादेशे शी त कर्तरि शप् इति शपि, शपः अधिप्रभृतिभ्यः शपः इति लुकि, त प्रत्ययस्य टेः एत्वे शी ते, त प्रत्ययस्य ङित्वात् धातोः प्राप्तस्य सार्वधातुकार्धातुकयोः इति सूत्रेण प्राप्तस्य गुणस्य किङिति च इति निषेधः सम्प्राप्तः। तं निषेधं बाधित्वा गुणार्थम् अत्र सूत्रम् अस्ति, तत् उपन्यस्यते। किमस्ति सूत्रं? शीङः सार्वधातुके गुणः। सार्वधातुकार्धातुकयोः इति सूत्रेणैव गुणः सिद्धः। तर्हि इदं सूत्रं किमर्थं? तत्र हेतुः दीयते, किङिति च इत्यस्यापवादः। सार्वधातुकार्धातुकयोः इति सूत्रेण प्राप्तस्य गुणस्य तु तादीनां प्रत्ययानां ङित्वात् किङिति च इति निषेधः प्राप्तः। तं निषेधं बाधित्वा तस्य अपवादभूतम् इदं सूत्रं, निषेधं बाधितुम् अनेन सूत्रेण गुणो विधीयते। सूत्रस्य अर्थः कः? शीङः धातोः गुणो भवति सार्वधातुके प्रत्यये परतः। यद्यपि ते सार्वधातुक प्रत्ययाः ङितः सन्ति, तथापि तेषु ङित्सु अपि प्रत्ययेषु परतः शीङ धातोः अन्त्यस्य ईकारस्य स्थाने गुणः एकारादेशो भवति। अनेन सूत्रेण अस्मिन् सूत्रे काचन अनुवृत्तिः नास्ति। शीङः इति षष्ठ्येकवचनं, सार्वधातुके सप्तम्येकवचनं, परसप्तमी वर्तते। गुणः इति प्रथमैकवचनम्, आदेशः अस्ति। शीङः धातोः सार्वधातुके प्रत्यये परतः गुणो भवति। अलोन्तस्य इत्यनेन धातोः अन्त्यस्य ईकारस्य स्थाने भवति। ईकारस्य गुणः कः भवति? एकारः। तेन शी इति ईकारस्य एकारे गुणे कृते सर्वेषु प्रत्ययेषु अयं गुणो भविष्यति। तो शे ते, शे इति धातुः, ते इति प्रत्ययः। उभयोर्योगे रूपं सिद्धं शेते। तस्य प्रयोगस्तु उक्त एव, शेते निपद्यमानस्य इति। द्विवचने आतामी परे आतामहटेः एत्वे शी आते, अशिङः सार्वधातुके गुणः इति सूत्रेण धातुः ईकारस्य गुणे एकारे शे आते, आकारे परे धातोः एचः एकारस्य एचोयवायावः इति अयादेशः। रूपं सिद्धं शयाते। बहुवचने झ प्रत्यये झस्य अदादेशे किं भवति? झकारस्य अदादेशो भवति। केन सूत्रेण भवति? सूत्रं वदन्तु। झोन्तः इति प्राप्तम् अन्तादेशं बाधित्वा झस्य अदादेशो भवति। केन सूत्रेण? सूत्रं वक्तव्यम्। आत्मनेपदेष्वनतः।
हाँ? अनतः अनकारात् अकार भिन्नात् वर्णात् परस्य झस्य आत्मनेपदेषु अदादेशो भवति। इदम् आत्मनेपदं वर्तते, शीङ् धातुः आत्मनेपदी अस्ति, तत्र प्रथम पुरुष बहुवचने झ प्रत्ययः अस्ति, तस्य झकारस्य स्थाने अनकारात् परत्वमपि वर्तते एव। धातौ अन्त्यवर्णः ईकारः, अकार भिन्नः, तस्मात् परः यः झः तस्य स्थाने अदादेशो भवति। किं रूपं जातं? शी अत टेः एत्वे शी अते। शिङः सार्वधातुके गुणः इत्यनेन निषेधं बाधित्वा धातोः ईकारस्य एकारे गुणे कृते किं रूपं जातं? शे अते। इदानीं रूढागमार्थं सूत्रम् अस्ति। किमस्ति सूत्रं? शीङो रुट्। शीङः परस्य झादेशस्य अतो रूढागमः स्यात्। शीङो रुट् इति सूत्रे पदद्वयं वर्तते। शीङः इति पंचम्येकवचनान्तं पदं, रुट् इति प्रथमैकवचनान्तं, रुट् इति आगमः वर्तते। अत्र अनुवृत्तिः अस्ति कस्य? झोन्तः इति सूत्रात् झः इत्यस्य, झः झकारस्य षष्ठ्यर्थः सम्बन्धः, स च स्थान्यादेशभावः, तझस्य स्थाने यः आदेशः झादेशः तस्य। किंच अतः इत्यपि पदम् अनुवृत्तं। कुतः? अदभ्यस्तात् इति सूत्रं प्रथमैकवचनान्तम् अत् इति पदम् अनुवृत्तं, तदत्र षष्ठ्यन्ततया विपरिणम्यते। तेन अतः इति प्रयोगः भवति। झादेशः यः अत्, झस्य स्थाने यः अत् आदेशः, तस्य अतः आदेशस्य रूढागमो भवति, रूढागमः स्यात्। कः आगमः भवति? रुट्, रुट् आगमः भवति। तत्र अनुबन्धलोपे कृते र इति अवशिष्यते। रुटि र इति शिष्यते। टकारस्य इत्संज्ञा उकारस्य इत्संज्ञा द्वयोर्लोपे र इति अवशिष्यते। कस्य अस्ति आगमः? अतः, अतः तित्वात्, तस्मात् पूर्वो भवति, पूर्वावयवो भवति तस्य। तित् आदिः कित् अन्तः भवति, आद्यन्तो प्रकृतौ इति सूत्रेण। यः प्रत्ययः अते इति अस्ति, सः प्रत्ययः रूढागमे कृते रते इति जातः। धातुः शे, प्रत्ययः रते, द्वयोर्योगे शेरते। एवं च प्रथम पुरुषे त्रिषु वचनेषु रूपाणि साधितानि। शेते, शयाते, शेरते। मध्यम पुरुषैक वचने था सह से इति आदेशे शिङः सार्वधातुके गुणः इति धातुः ईकारस्य गुणे एकारे शे से, शे इति इणः एकारात् परस्य, से इति प्रत्ययावयव सकारस्य आदेश प्रत्यययोः इति मूर्धन्यादेशे रूपं सिद्धं शेषे। तिङन्तम् अपि पदम् अस्ति, शेषे सुबन्तम् अपि पदम् अस्ति। सूत्रम् अस्ति शेषे, तत् सुबन्तं पदम् अस्ति। शेषशब्दात् सप्तम्यक वचने रूपम्। इदं शिङ् धातोः लटि लकारे मध्यम पुरुषैक वचने शेषे। द्विवचने आथामि शयाथे, बहुवचने ध्वमि शेध्वे। उत्तम पुरुषे इति इकारस्य एकारे धातोः गुणे शे ए एकारस्य अयादेशे शये। द्विवचने शेवहे, बहुवचने शेमहे। एवं च शिङ् धातोः लटि रूपाणि सिद्धानि शेते, शयाते, शेरते, शेषे, शयाते, शेध्वे, शये, शेवहे, शेमहे।
अत्रैव धातौ शम इति उपसर्गो यदा योज्यते तदा धातोः अर्थः भवति संशयः। संशयः तत्रापि शी अयमेव धातुः। शम इति उपसर्गः, शयः शिङ् धातोः तदन्तं रूपं शयः। संशयः, संशयः कः? सन्देहः। तत्र दिः धातुः, सन्देहः इत्यत्र दिः धातुः। दिः धातुः अपि अत्रैव अदादिप्रकरणे पूर्वम् आगतः। दिः उपचये, उपचयो वृद्धिः, दिग्धिदिग्धः दिहन्ति। शिङ् धातोः संशयः, दिः धातोः सन्देहः। उभावपि पदौ सन्देहार्थकौ। लटि रूपाणि साधितानि अग्रे लिटि। शिङ् धातोः लिटि आत्मनेपदे प्रथम पुरुष एकवचने तादेशे तस्य एषादेशे शी ए धातोर्द्वित्वे शी शी ए पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे ह्रस्वः इति ईकारस्य ह्रस्वे शी शी ए। अत्र गुणस्य किङ् इति च इति निषेधो भवति। असंयोगाल् लिट् कित् लिडादेशाः कितः सन्ति, अतः किङ् इति च इति गुणनिषेधे जाते ईकारस्य अचिष्णुत् धातु भ्रुवाङ् इति प्राप्तम् इयङादेशं बाधित्वा एरनेकाचो संयोग पूर्वस्य। अनेकाच अंगम वर्तते शीशी, तत्र ईकारः अस्ति असंयोगपूर्वः, तस्य ईकारस्य यण् भवति यकारः। यणादेशे कृते रूपं सिद्धं किं? शिष्ये, शिष्याते, शिष्यिरे, शिष्यिषे, शिष्याथे, शिष्यिध्वे, शिष्यिध्वे, शिष्ये, शिष्यिवहे, शिष्यिमहे। अयं धातुः सेट् वर्तते। स्मर्यते? धातुरयं सेट् अस्ति। कारिका स्मर्यते? शीं स्नु नु क्षु श्वीडिं श्रीवि। अजन्तेषु सेटां धातूनां पाठो वर्तते। तत्र पठितेषु धातुषु शीं धातुः अस्ति, अयं सेट् अस्ति, अनुदात्तो नास्ति। अतः लिटि लकारे अपि से प्रत्ययस्य वहि प्रत्ययस्य महि प्रत्ययस्य इडागमः नित्यं संजातः, तथैव लुटि लकारे तासः इडागमो भवति। तासि परे धातोः गुणो भवति सार्वधातुकार्धातुकयोः इत्यनेन। ईकारस्य गुणः एकारः, एकारस्य अजादौ प्रत्यये परे अयादेशः, तेन रूपाणि भवन्ति शयिता, शयितारौ, शयितारः, शयितासे, शयितासाथे, शयिताध्वे, शयिताहे, शयितास्महे, शयितास्महे। एवमेव लृटि तत्रापि स्यस्य इडागमे धातोः सार्वधातुकार्धातुकयोः इत्यनेन गुणे एकारे अयादेशे सकारस्य स्य प्रत्ययावयवस्य आदेशप्रत्यययोः इति मूर्धन्यादेशे रूपाणि भवन्ति शयिष्यते, शयिष्येते, शयिष्यन्ते, शयिष्यसे, शयिष्येथे, शयिष्यद्वे, शयिष्ये, शयिष्यावहे, शयिष्यामहे। लोटि लड्वत् सिंहः सार्वधातुके गुणः इति गुणो भविष्यति। बहुवचने झस्य अदादेशे कृते शिङो रूट् इति रूडागमो भविष्यति, तेन रूपाणि भवन्ति। आमेतः इत्यनेन एकारस्य आमादेशे कृते शेतां, शयातां, शेरतां, शेष्व, शयातां, शेध्वं, शयै, शयावहै, शयामहै। एषु त्रिषु प्रयोगेषु शयै, शयावहै, शयामहै एतेषु तु सार्वधातुकार्धातुकयोः इत्यनेनैव गुणो भविष्यति। आडागमे कृते आट्पित् वर्तते, अतः गुणनिषेधस्तु अत्र प्राप्त एव नास्ति।
अतः निषेधापवादः यः सिंहः सार्वधातुके गुणः तस्य नावकाशः सार्वधातुकार्धातुकयोः इति सूत्रेणैव ईकारस्य गुणे एकारे अयादेशे शयै शयावहै शयामहै। लङि लकारे अडागमे अशेत अशयाताम अशेरत अशेथाः अशयाथाम अशेध्वम। अग्रे उत्तम पुरुषैक वचने अशयि धातोः ईकारस्य गुणे एकारे इति प्रत्यये अयादेशे अशयि अशेवहि अशेमहि। विधिलिंगी शयित स्युडागमे तकार थकारयोः सुडागमे द्वयोः सकारयोः लिंगः सलोपोऽनन्त्यस्य इति लोपे बलिपरे इयः यकारस्यापि लोपे धातोः ईकारस्य गुणे सिंहः सार्वधातुके गुणः इत्यनेन इकारस्य गुणे एकारे एकारस्य अयादेशे सम्मेलने रूपाणि भवन्ति शयित शय्यातां शयिरन् शयिथाः शय्याथां शयिध्वं शय्य शयिवहि शयिमहि। न संशयित अर्थात संशयो न विधातव्यः संशयो न करणीयः। आशीर्लिंगी स्युडागमे सुडागमे धातोः इकारस्य गुणे एकारे अयादेशे अत्र तु सार्वधातुकत्वाभावात् सिंहः सार्वधातुके गुणः इत्यनेन न किन्तु सार्वधातुकार्धातुकयोः इत्यनेनैव गुणो भवति। स्युडागम विशिष्टस्य प्रत्ययस्य इडागमे स्युटः सकारस्य असुटश्च सकारस्य षत्वे रूपं भवति शैशिष्ट शैशियास्तां शैशिरन् शैशिष्ठाः शैशियास्थां शैशिध्वं शैशिध्वं शैशीय शैशीवहि शैशीमहि। लुङि लकारे सिचः इडागमे धातोः इकारस्य गुणे एकारे अयादेशे सिचः सकारस्य षत्वे तकारस्य ष्टुत्वे अशयिष्ट अशयिषाताम् अशयिषत अशयिष्ठाः अशयिषाथाम् अशयिध्वम् अशयिषि अशयिष्वहि अशयिष्महि। ध्वमि रूपद्वयं भवति अशयिध्वम् अशयिध्वम्। लृङि अशयिष्यत अशयिष्येताम् अशयिष्यन्त अशयिष्यथाः अशयिष्येताम् अशयिष्यध्वम् अशयिष्ये अशयिष्यावहि अशयिष्यामहि। एतानि रूपाणि जातानि। ग्रन्थे कानिचन रूपाणि लिखितानि। शेते शयाते शिङोरुट् रुडागमे कृते बहुवचने लटि शेरते शेषे मध्यम पुरुषैक वचने शेध्वे मध्यम पुरुष बहुवचने शये उत्तम पुरुषैक वचने शेवहे लटि लकारे उत्तम पुरुष द्विवचने शिष्ये लिटि लकारे प्रथम पुरुषैक वचने शयिता धातु सेट्कत्वं दर्शयितुं शयिता इति रूपं लिखितं लुटि लकारे प्रथम पुरुषैक वचने अशेत लङि लकारे प्रथम पुरुषैक वचने शयीत विधिलिंगी प्रथम पुरुषैक वचने अशयिष्ट लुङि लकारे प्रथम पुरुषैक वचने आशीर्लिंगी तो शयिशिष्ट इति रूपाणि उक्तानि एव। एवं प्रकारेण शेङ् धातोः सर्वाणि रूपाणि उक्तानि। अग्रे परस्मैपदिनः धातवः आगच्छन्ति। किं लिखितं वर्तते अथ कौत्यन्ता कौत्यन्ता कु धातुः अस्ति कौत्यन्तः कः
कु धातुः कः अस्ति? कु शब्दे कौति। स्तुय धातोः प्राक् स्तुय धातुस्तु ङित्वात् उभयपदी वर्तते, तस्मात् प्राक् कु धातु पर्यन्तं कौति। कु धातोः लटि लकारे प्रथम पुरुषैकवचने रूपं भवति कौति। स्थिपः निर्देशः अस्ति कौत्यन्ताः अर्थात् कु धातु पर्यन्तम् अग्रे ये धातवः सन्ति ते परस्मैपदिनः सन्ति। मध्ये एकः धातुः उभयपदी वर्तते, कः? ऊर्णुः। ऊर्णुस्तु उभयपदी ङित्वात् ऊर्णुय धातुः अस्ति, तसः उभयपदी वर्तते। अन्ये कुपर्यन्तं सर्वे धातवः परस्मैपदिनः सन्ति। एतेषां पाठः अग्रिमे दिवसे भविष्यति। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्तिः।